श्रीमते रामानुजाय नमः। अथ तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच बहिरन्तर्पुरद्वारः सर्वा पूर्ववदावृताः ततो बालध्वनिं श्रुत्वा गृहपाला समुत्थिताः। बहिरन्तपुरद्वारः सर्वा पूर्ववदावृताः ततो बालध्वनिं श्रुत्वा गृहपाला समुत्थिताः। ते तु तूर्णम् उपवृज्य देवक्या गर्भजन्म तत् आचख्यु भोजराजाय यदुद्विग्नः प्रतीक्षते। स तल्पात् तूर्णमुत्थाय कालोऽयमिति विह्वलः सूतिकागृहमगात् तूर्णं प्रस्खलं मुक्तमूर्धजः। तमाह भ्रातरं देवी कृपणा करुणं सती स्नुषेयं तव कल्याण स्त्रियं मा हन्तुमर्हसि। बहो हिंसिता भ्रातः शिशवपावकोपमाः त्वया दैव निःसृष्टेन पुत्रिकैका प्रदीयतां। नन्वहं ते ह्यवरजा दीना हतसुता प्रभो दातुमर्हसि मन्दाया अङ्गे मां चरमां प्रजां। श्रीशुक उवाच उपगुह्यात्मजामेव रुदत्यादीनदीनवत् याचितस्तां विनिर्भत्स्य हस्ताद् आचिच्छिदे खलः। तां गृहीत्वा चरणयोर्जातमात्रां स्वसुसुताम् अपोथयत् छिलापृष्ठे स्वार्थोन्मूलितसौहृदः। ता तद्धस्तात् समुत्पत्य सद्यो देव्यम्बरं गता अदृश्यतानुजा विष्णोः सायुधाष्टां महाभुजा दिव्यस्रग् अम्बरालेप रत्नाभरणभूषिता धनुशूलेषु चर्मासि शङ्खचक्रगदाधरा सिद्धचारणगन्धर्वैर् अप्सरकिन्नरोरगैः उपाहृतौरुबलिभिः स्तूयमानेदम् अब्रवीत्। किं मया हतया मन्दजातः खलु तवान्तकृत यत्र क्वा पूर्वशत्रुर्मा हिंसीः कृपणान् वृथा इति प्रभाष्य तन्देवी माया भगवती भुवि बहुनामनिकेतेषु बहुनामा बभूवः। तयाभिहितम् आकर्ण्य कंस परमविस्मितः देवकीं वसुदेवञ्च विमुच्य प्रश्रितो ब्रवीत्। अहो भगिन्यहो भाम मया वां बत पाप्मना पुरुषादिवापत्यं बहवो हिंसिता सुताः। स त्वहं त्यक्तकारुण्यः त्यक्तज्ञातिसुहृत्खलः कान् लोकान् वै गमिष्यामि ब्रह्मैव मृतश्वसन्। दैवम् अप्यनृतं वक्ति न मत्या एव केवलं यद्विश्रम्भादहं पापः स्वसुर्निहतवान् शिशून्। मा शोचितं महाभागावात्मजान् स्वकृतं भुजः जान्तवो न सदैकत्र दैवाधीनास्तदा सते। भुवि भौमानि भूतानि यथा यान्त्यपयान्ति च नायमात्वा तथैतेषु विपर्येति यथैव भूः। यथा नेवं भेदो यत आत्मविपर्ययः देहयोगवियोगौ च संसृतिर्न निवर्तते। तस्माद् भद्रे स्वतनयान् मया व्यापादितानपि मानुषोचयतः सर्वः स्वकृतं विन्दते वशः। यावद्धतोऽस्मि हन्तास्मीत्यात्मानं मन्यते स्वदृक् तावत् तदभिमान्यज्ञो बाध्यबाधकतां यात्। क्षमध्वं मम दौरात्म्यं साधवो दीनवत्सलाः इत्युक्त्वा श्रुमुखः पादौ श्यालः स्वस्रोरथाग्रहीत् मोचयामास निगडात् विश्रब्धः कन्यकागिरा। देवकीं वसुदेवञ्च दर्शयनात्मसौहृदं भ्रातु समनुतप्तस्य क्षान्तरोषा च देवकी व्यसृजद् वसुदेवश्च प्रहस्य तमुवाचः। एवमेतन्महाभाग यथा वदसि देहिनाम् अज्ञानप्रवाहन्धीः स्वपरेति भिधायतः शोकहर्षभयद्वेष लोभमोहमदान्विताः मिथो ग्रन्थं न पश्यन्ति भावैर्भावं पृथग्दृशः। श्रीशुक उवाच कंस एवं प्रसन्नाभ्यां विशुद्धं प्रतिभाषितः देवकी वसुदेवाभ्याम् अनुज्ञातो विशद्गृहं। तस्यां रात्र्यां व्यतीतायां कंस आहूय मन्त्रिणः तेभ्यः आचरितसर्वं यदुक्तं योगनिद्रया आकर्ण्य भर्तुगदितं तमूचुर्देवशत्रवः देवान् प्रति कृतामर्षा दैतेया नातिकोविदाः। एवं चेत्तर्हि भोजेन्द्र पुरग्रामवजादिषु निर्दशांश्च हनिष्यामोऽद्य वै शिशून्।
किमुद्यमैः करिष्यन्ति देवा समरभीरवः नित्यम् उद्विग्नमनसो ज्याघोषैर्धनुषस्तव अस्य तस्ते शरव्रातैर्हन्यमाना समन्ततः जिरीविषव उत्सृज्य पलायनपराययोः केचित् प्राञ्जलयो दीना न्यस्तशस्त्रादिवौकसः मुक्तकच्छ शिखा केचित् भीता स्म इति वादिनः न त्वं विस्मृतशस्त्रास्त्रान् विरथान् भयसंवृतान् हंस्यन् यासक्तविमुखान् भग्नचापान् अयुध्यतः किं क्षेमशूरैर्विबुधैर् असंयुगविकथनैः रहोजुषा किं हरिणा शम्भुना वा वनौकसा किमिन्द्रेणाल्पवीर्येण ब्रह्मणा वा तपस्यता तथापि देवा सापत्न्यान् नोपेक्ष्या इति मन्महे ततस्तन्मूलखनने नियुङ्क्ष्वास्मान् अनुव्रतान् यथा मयोऽङ्गे समुपेक्षितो नृभिर्न शक्यते रूढपदश्चिकित्सितुं यथेन्द्रियग्राम उपेक्षितस्तथा रिपुर्महान् बद्धबलो न चाल्यते मूलं हि विष्णुर्देवानां यत् धर्मसनातनः तस्य च ब्रह्म गोविप्रास्तपो यज्ञाः स दक्षिणाः तस्मात् सर्वात्मना राजन् ब्राह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलान् गाशहन्मो हविर्दुघाः विप्रागावश वेदाश तपःसत्यं दमश्चमः श्रद्धा दया तितिक्षा च कृतवश हरेस्तनोः स हि सर्वसुराध्यक्षो ह्यसुरद्विद्गुहाशयः तन्मूला देवता सर्वासेश्वरा स चतुर्मुखाः अयं वै तद्वधोपायो यदृषीणां विहिंसनां श्रीशुक उवाच एवं दुर्मन्त्रिभिः कंसः सह सम्मन्त्रे दुर्मतिः ब्रह्महिंसां हितं मेने कालपाशावृतोऽसुरः सन्दिश्य साधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दिक्षु दानवान् गृहमाविशत् ते वै रजप्रकृतिः तमसा मूढचेतसः सतां विद्वेषमाचेरुः आरागतमृत्यवः आयुष्यं यशोधर्मं लोकानाशिषे एव च हन्ति श्रियांसि सर्वाणि पुंसो महदतिक्रमः आयुष्रियं यशोधर्मं लोकानाशिषे एव च हन्ति श्रियांसि सर्वाणि पुंसो महदतिक्रमः हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे चतुर्थोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु।